मम प्रियाः देशवासिनः नमस्कारः। अद्य भवद्भिः साकं मन की बात मनोगतम् एतादृशे काले संविभाजयामि यदा कोरोना संक्रमणम् अस्माकं सर्वेषां धैर्यं दुःखसहन सीमानं च परीक्षते। अस्मदीयेषु बहुसंख्यम् अस्मान् अकाले एव परित्यज्य प्रयातम्। कोरोना महामार्या ते अस्मत्तः आच्छिन्नाः सन्ति। कोरोना संक्रमणस्य प्रथमायाः वीच्याः साफल्यपुरस्सरं सामुख्यानन्तरं देशः उत्साहभरितः आसीत्, आत्मविश्वाससमन्वितः अवर्तत, किञ्च अमुना झञ्झावातेन देशः सन्ताडितः। सखायः विगतेषु दिनेषु एतत् संकटपरिहारार्थं विभिन्नानां क्षेत्राणां विशेषज्ञैः साकं दीर्घा चर्चा सञ्जाता। अस्माकं औषधोद्योगानां जनाः स्युः, सूच्यन्तः प्रवेशौषधनिर्मातरो वा भवेयुः, आहोस्वित् ऑक्सीजन उत्पादनेन सम्बद्धाः जनाः वा चिकित्साक्षेत्रस्य निष्णाताः स्युः, ते नैजान् महत्त्वपूर्णान् परामर्शान् प्रशासनाय प्राददुः। कालेऽस्मिन् अस्माभिः युद्धमेतज्जेतुं निष्णातानां वैज्ञानिकानां च परामर्शेभ्यः प्राथमिकता प्रदेया। राज्य प्रशासनानां प्रयत्नान् अग्रे सारयितुं भारत सर्वकारः पूर्णशक्त्या संलग्नः। राज्य प्रशासनानि अपि स्वीय दायित्वं निभालयितुं सर्वात्मना प्रयतन्ते। सखायः कोरोना प्रकोपं विरुध्य कालेऽस्मिन् देशस्य चिकित्सकाः स्वास्थ्यकर्मिणः च बृहद् युद्धं कुर्वन्ति। विगतैकवर्षे अस्य व्याधेः विषये ते प्रत्येकप्रकारम् अनुभवमपि कृतवन्तः। अस्माभिः साकं साम्प्रतं मुम्बय्याः प्रसिद्धः चिकित्सकः डॉक्टर शशांक जोशी अपि आत्मानं संयोजयति। डॉक्टर शशांकः कोरोना उपचारस्य अमुना सम्बद्धस्य अन्वेषणस्य च मौलिकम् अनुभवं सन्धारयति। असौ इंडियन कॉलेज ऑफ फिजिशियन्स इति महाविद्यालयस्य अधिष्ठाता अपि अवर्तत। आगच्छन्तु डॉक्टर शशांकेन सम्भाषामहे। मोदी जी नमस्कारः। डॉक्टर शशांकः। डॉक्टर शशांकः नमस्कारः महोदय। मोदी जी नातिचिरं भवता सम्भाषितुम् अवसरः लब्धः आसीत्। भवतः विचाराणां स्पष्टता मह्यमतितराम् अरोचत। मामेतत् प्रतीतं यत् देशस्य सर्वेपि नागरिकाः भवतः विचारैः अवगताः स्युः। यानि वृत्तानि श्रूयन्ते तान्यहं प्रश्नरूपेण अत्रोपस्थापयामि। डॉक्टर शशांक, भवन्तः सर्वे साम्प्रतम् अहर्निशं जीवनस्य रक्षाकर्मणि संलग्नाः सन्ति। सर्वप्रथमं त्वहं वाञ्छामि यत् भवान् कोरोना संक्रमणस्य द्वितीयायाः वीच्याः विषये जनान् सूचयतु। चिकित्सकीयदृशा इयं केन प्रकारेण पृथक् वर्तते, अथ च किं किम् अवधानम् आवश्यकं, तथा च कठिनेऽस्मिन् काले वयं केन प्रकारेण रचनात्मिकां प्रवृत्तिं सन्धारयितुं शक्नुयाम। डॉक्टर शशांकः धन्यवादः महोदय। अयं यो द्वितीयः कोरोना प्रवाहः आगतः सो हि रंहसा आगतोऽस्ति। अतः यावान् प्रथमः प्रवाहः आसीत् तदपेक्षया अयं विषाणु अतिरंहसा प्रचलति। परं च सुखदं वृत्तं तु इदमेव यत् तदपेक्षया जवीयस्यागत्या पुनः स्वास्थ्यलाभः अपि अवाप्यते। मृत्युमितिश्चापि न्यूनतरा अस्ति। अस्मिन् च अन्तरद्वयं वा त्रयं वर्तते। प्रथमं तु युवजनेषु बालेषु चापि एतत् संक्रमणम् ईषत् परिलक्ष्यते। पूर्वं यत् लक्षणमासीत् श्वासावरोधः, शुष्ककाशः, ज्वरः, एतानि लक्षणानि तु सन्त्येव। युगपदेव ईषत् गन्धावरोधः, स्वादापगमः चापि स्तः। तथा च जनाः किञ्चित् भीताः अपि सञ्जाताः। न मनागपि भीतिरस्तु। जनानां प्रतिशतं 80-मितं 90-मितं वा न किमपि लक्षणं द्योतयति। म्यूटेशन इति यत् विक्रिया विषये वदन्ति ततः भीतिः मास्तु। एतादृशीनि उत्परिवर्तनानि तु भवन्त्येव। यथा वयं वासांसि परिवर्तयामः तथैव विषाणुरपि स्वीयं वर्णं विपरिवर्तयति। अतएव मनागपि भीतेः वृत्तं नास्ति। तथा च वयं संक्रमण प्रवाहमेनम् अतिक्रमिष्यामः। संक्रमण प्रवाहः आयाति प्रयाति च, तथैव विषाणवोऽपि आयान्ति प्रयान्ति च। तर्हि एतानि एव विभिन्नानि लक्षणानि सन्ति।
चिकित्सकीय दृष्ट्या अस्माभिः नूनं सावधानैः भाव्यम्। अन्यतरत्तु 14तः 21 दिनानि यावत् इयं कोविड समय सारणी वर्तते। अस्मिन्नवधौ वैद्यस्य परामर्शः स्वीकर्तव्यः। मोदी जी, डॉक्टर शशांक, मम कृतेपि भवता यद् विश्लेषितम् अतितरां रुचिकरं वर्तते। अहम् अनेकानि पत्राणि अवाप्नवम्, येषु उपचारविषयेपि जनानां बहुविधाः आशंकाः वर्तन्ते। केषाञ्चन औषधानाम् अभियाचनानि समधिकानि सन्ति। अतोऽहम् अभिलषामि यत् कोविड संक्रमणस्य उपचारविषयेपि भवान् जनान् अवश्यमेव सूचयतु। डॉक्टर शशांकः: एवं महोदय, जनाः क्लिनिकल ट्रीटमेंट इति नैदानिकम् उपचारम् अतिविलम्बेन प्रवर्तयन्ति, तथा च रोगः स्वयमेव उपशमितो भविता इति विश्वसन्ति। अथ च जंगमदूरभाषोपरि अधिगम्यमानेषु वृत्तेषु विश्वसन्ति। यदि एते प्रशासनेन प्रदत्ताः सूचनाः अनुसरन्ति चेत् काठिन्यानि नैव सम्मुखम् आयान्ति। तर्हि कोविड संक्रमणे क्लिनिक ट्रीटमेंट प्रोटोकॉल निदानोपचार संविद् वर्तते। तस्यां त्रिप्रकारिका तीव्रता अस्ति। ईषत् वा अतीव्र कोविड, मध्यमं वा अल्पं कोविड, तथा च तीव्रं कोविड संक्रमणं यद्धि सीवियर कोविड उग्रं कोविड संक्रमणम् इत्युच्यते तदेव एतदस्ति। तर्हि यद्धि अतीव्र कोविड अस्ति तदर्थं वयम् ऑक्सीजन निभालनं कुर्मः, पल्स इति नाडी स्फुरणं वीक्षामहे, ज्वरम् अनुवीक्षामहे। ज्वरं वर्धते चेत् कदाचित् पैरासिटामोल सदृशौषधं वयं प्रयुञ्जामहे। तथा च स्वीय चिकित्सकः नूनं सम्पर्कणीयः। यद्धि मध्यमं वा अल्पं कोविड तथा च तीव्रं कोविड संक्रमणं भवति चेत् स्वीय चिकित्सकः नूनं सम्पर्कणीयः। समुचितानि अल्पार्घाणि चौषधानि उपलभ्यन्ते। एतेषु यानि स्टेरॉइड्स इति रासायनिकौषधानि सन्ति तानि जीवनं रक्षितुं शक्नुवन्ति। यानि इन्हेलर्स इति श्वासित्राणि दातुं शक्नुमः। टैब्लेट इति गुलिकां दातुं पारयामः। युगपदेव प्राणवायुप्रदानमपि आवश्यकं भवति। एवं हि एतदर्थं लघवः अल्पाश्च समुपायाः सन्ति। परं च प्रायेण किं सञ्जायमानमस्ति यत् एकं नवीनं प्रयोगात्मकम् औषधं वर्तते। तस्य नामास्ति रेमडेसिविर। अमुना औषधेन अन्यतमलाभो नूनं भवति यत् अस्य प्रयोगेण चिकित्सालये दिनद्वयं वा दिनत्रयं न्यूनं स्थातव्यं भवति। तथा च नैदानिक स्वास्थ्य लाभार्थं किञ्चित् साहाय्यं भवति। एतदौषधमपि तदैव प्रभवति यदा आरम्भिकेषु 9 वा 10 दिनेषु प्रदीयते। तथा च एतत् 5 दिनार्थमेव प्रदीयते। तर्हि ये जनाः रेमडेसिविर औषधम् अनुधावन्ति सुतरां तैः एवं नैव कर्तव्यम्। कार्यमिदम् औषधस्य एव नास्ति। ये प्राणवायुम् अपेक्षन्ते, ये चिकित्सालये प्रविष्टाः सन्ति, तैः चिकित्सकस्य कथनानुसारेण एव व्यवहर्तव्यम्। सर्वेपि एतद् अवगच्छन्तु इत्यस्ति परमावश्यकम्। वयं प्राणायामं करिष्यामः। अस्माकं शरीरस्य लंग्स इति फुफ्फुसं किञ्चित् विस्तारयिष्यामः। तथा च हेपरिन इति रक्तस्य तनूकरणार्थं सूच्यौषधं स्वीकरिष्यामः च। एतानि लघु लघूनि औषधानि दास्यामः चेत् प्रतिशतं 98 मिताः जनाः स्वस्थाः भवन्ति। अतः सकारात्मिका मनोवृत्तिः अतितराम् आवश्यकी वर्तते। उपचार संवित् नूनं वैद्यस्य परामर्शानुसारेण स्यात्। अन्यानि च यानि महार्घाणि औषधानि सन्ति तेषाम् अनुधावनं न मनागपि आवश्यकम्। महोदय, अस्माकं पार्श्वे समुचिताः उपचाराः प्रवर्तन्ते। प्राणवायुरपि अस्ति। वेंटिलेटर इति वायुव्यजनानामपि सौविध्यं विद्यते। सर्वमपि अस्ति महोदय। तथा च कदाचित् एतानि औषधानि यदि अधिगम्यन्ते चेत् तदा योग्यजनेभ्यः एव प्रदेयानि। एतदर्थं सुबहु भ्रमः प्रसारितोऽस्ति। अतः एतद्विषयकं स्पष्टीकरणमिदं दातुं वाञ्छामि महोदय। यत् अस्माकं पार्श्वे विश्वस्य उत्कृष्टः उपचारः उपलब्धोऽस्ति। भवान् अवलोकयिष्यति यत् भारते उत्कृष्टा पुनः स्वास्थ्यलाभमितिः वर्तते। भवन्तः यदि यूरोप अमेरिका देशैः सह तुलनां करिष्यन्ति तर्हि ततः एव अस्माकम् उपचार संविदा रोगिणः पुनः स्वास्थ्यलाभम् अवाप्नुवन्ति महोदय। मोदी जी, डॉक्टर शशांक, भवते भूयो भूयो धन्यवादाः।
डॉक्टर शशांकेन याः सूचना अस्मभ्यं प्रदत्ताः ताः नितराम् आवश्यक्यः तथा च अस्माकं सर्वेषां कृते कार्यसाधिकाः भविष्यन्ति। सखायः ममाग्रहः वर्तते यत् भवद्भिः यदि किञ्चिदपि ज्ञातव्यं स्यात् आशंका वा भवेत् तर्हि समीचीन स्रोतोभिः सूचनाः अवाप्तव्याः। ये भवतां पारिवारिक चिकित्सकाः प्रतिवेशी भिषजाः वा स्युः तैः साकं दूरभाषेण परामर्शः कर्तव्यः। अहं पश्यामि यदस्माकं बहवः चिकित्सकाः स्वयमपि एतद् दायित्वम् उद्वहन्ति। नैके चिकित्सकाः सामाजिकमाध्यमैः जनेभ्यः सूचनाः प्रसारयन्ति। दूरभाष वाट्सअप आदिभिश्च निर्देशनं कुर्वाणाः सन्ति। नैकेषां चिकित्सालयानां जालवाहिन्यः सन्ति यत्र सूचनाः उपलब्धाः वर्तन्ते। जनाश्च चिकित्सकानां परामर्शमपि गृहीतुं शक्नुवन्ति। एतत् सर्वम् अतीव प्रशंसनीयमस्ति। साम्प्रतम् अस्माभिः साकं श्रीनगरतः डॉक्टर नाविद नजीर शाहः आत्मानं संयोजयति। डॉक्टर नाविदः श्रीनगरस्य शासकीय चिकित्सा महाविद्यालये आचार्यत्वेन कार्यं करोति। तेन हि स्वीय पर्यवेक्षणे अनेके कोरोना रोगिणः उपचारिताः। रमजानस्य अस्मिन् पवित्रमासेपि डॉक्टर नाविदः स्वीय दायित्वं सुबहु निभालयति। अस्माभिः साकं सम्भाषणार्थं तेन अवसरः प्रापितः। आगच्छन्तु तेन सम्भाषामहे। मोदी जी। नाविद महोदय नमो नमः। डॉक्टर नाविदः नमस्ते माननीयः। मोदी जी। डॉक्टर नाविद मन की बात प्रसारणस्य अस्माकं श्रोतृभिः अस्मिन् दुष्काले संभ्रम प्रबंधन विषये प्रश्नाः उत्थापिताः। भवान् स्वीयानुभवैः कथं तान् समाश्वासयिष्यसि? डॉक्टर नाविदः पश्यन्तु, यदा कोरोना आरभत तदा काश्मीरे अस्माकं नगरीय चिकित्सालयः प्रथम कोविड रुग्णालयत्वेन निर्धारितः, यो हि चिकित्सा महाविद्यालयाधीनः अवर्तत। तत्समये सर्वत्रैव भयाशंका समन्वितः परिवेशः प्रावर्तत। जनाः कोविड संक्रमणं मरणादेशमिव अवगच्छन्ति स्म। अस्माकं चिकित्सालयेपि ये भिषज्ञाः उपचिकित्साकर्मिणश्च कार्यरताः आसन् तेपि भयत्रस्ताः अवर्तन्त यद्वयं कथं संक्रमितान् परिचारयिष्यामः। अस्मास्वपि संक्रमणस्य आशंका तु नास्ति इति, परं समयान्तरालेन अवगतं यद्यदि वयं प्रतिरक्षोपायानां सम्यगाचरणं विधास्यामः तावन्न केवलं स्वयं सुरक्षिताः भविष्यामः, परं अन्ये कार्मिकाश्चापि परिरक्षिताः स्थातुमर्हन्ति। अस्माभिः दृष्टं यत् केचन संक्रमिताः लक्षणहीनाः आसन्, येषु रोगस्य किमपि लक्षणं प्रत्यक्षं नासीत्। प्रायः प्रतिशतं 90-95 मिताः जनाः भेषजं विनैव स्वस्थाः भवन्ति। एतेन कोरोना भीतिः पर्याप्तरूपेण अपाकृता। अद्य द्वितीयचरणात्मके संचारी रोगचरणेपि सन्त्रासस्य आवश्यकता नास्ति। याः अपि स्थापिताः मानक रोगापवारण प्रक्रियाः सन्ति, यासु मुखावरणं, हस्तनिष्कीटीकरणं, सामाजिक दूरत्वम् अथवा जनसंकुल परिहरणं चेति प्रमुखाः, एतेषां पालनं करवाम तर्हि स्वीय दैनिक दायित्वानां निर्वहणमपि निष्कण्टकं कर्तुं पारयाम। रोगात् चैतस्मात् सुरक्षामपि अवाप्स्यामः। मोदी जी। डॉक्टर नाविद सूच्यौषध विषयेपि जनानां नैके प्रश्नाः सन्ति, यथा एतेन कियती सुरक्षा अवाप्स्यते, सूच्यौषध सेवनानन्तरं कियत् समाश्वासनं भवति, अस्मिन् विषयेपि कथयतु, श्रोतॄणां बहु लाभः भविष्यति। डॉक्टर नाविदः यदा कोरोना संक्रमणं प्रथमं समागतं तदा अस्मत्सकाशं कोविड-19 इत्यस्य कृते कोऽपि प्रभावी चिकित्साविधिः उपलब्धः नैवावर्तत। साम्प्रतं सुरक्षोपायैः साकं सूच्यौषधप्रयोगेण चापि रोगोपशमनं सम्भाव्यं जातम्। अद्य अस्माकं देशे सूच्यौषधद्वयं कोवैक्सीन्, कोविशील्ड चोपलब्धं, यद्धि स्वदेशनिर्मितमस्ति। एतयोर्निर्मातृसमवायैः यत् परीक्षणम् आचरितं तस्यानुसारेण एतयोः प्रभावी प्रतिशतं 60तः अधिकतरमस्ति। यदि वयं जम्मूकाश्मीर विषये कथयामः तर्हि अस्मिन् केन्द्रशासिते प्रदेशे साम्प्रतं 15-16 लक्षमितैः जनैः सूच्यौषधं सेवितम्। सामाजिकमाध्यमेषु
अस्य पार्श्वप्रभावविषयेयाः अपि मिथ्यावधारणा सम्भ्रमाः वा अवर्तन्त तेषु कोऽपि दुष्प्रभावः नैवावाप्तः। यत्किमपि प्रायशः केनापि सूच्यौषधेन साकं वर्तते, यथा ज्वरागमनं, देहपीडनं, सूचिस्थलपीडा चेत्यादयः एव पार्श्वप्रभावाः अस्माभिः प्रत्येकं रोगिणि अनुभूताः। कोऽपि गभीर दुष्प्रभावः आसाम्प्रतं नैव परिलक्षितः। अन्यतः जनेषु एषापि आशंका अवर्तत यत् सूच्यौषधस्य सेवनानन्तरं जनाः संक्रमिताः भवितुम् अर्हन्ति। अस्मिन् सन्दर्भेऽपि सूच्यौषध निर्मातृसमवायानां मार्गदर्शन संहितायां दर्शितमस्ति यत् औषध सेवनानन्तरं संक्रमणं भवति चेत् तर्हि रोगस्य गाम्भीर्यं, काठिन्यं वा अतिशयं न भविष्यति। तदनन्तरम् एषः रोगः संक्रमितानां कृते मरणान्तः न भविता। अतएव सूच्यौषधविषये मिथ्याधारणाः सर्वथा अपाकरणीयाः। मे मासस्य प्रथमदिवसतः ये केऽपि अखिलदेशे 18 वर्षतः अधिकवयस्याः सन्ति तैः सूच्यौषधम् अवश्यमेव स्वीकरणीयम्। जनान् वयं निवेदयामः यत् सूच्यौषधं सेवन्ताम् आत्मानं सुरक्षितं च कुर्वन्तु। अनेनैव समाजः, समुदायश्चापि कोविड-19 इत्यस्य संक्रमणात् सुरक्षितः भविष्यति। मोदी जी, डॉक्टर नावीद, भवते सुबहु धन्यवादाः। रमजान मासस्य च भूयस्याः शुभकामनाः। डॉक्टर नावीदः, बहुशः धन्यवादाः महोदय। मोदी जी, बान्धवः, कोरोना संक्रमणस्य अस्मिन् संकटकाले सूच्यौषधे महत्त्वं सर्वैः ज्ञायते। अतः ममाग्रहः वर्तते यत् सूच्यौषधविषये केनापि जनापवादेन दिग्भ्रमिताः नैव भवन्तु। भवद्भिः ज्ञातं स्यात् यत् भारत सर्वकार पक्षतः सर्वेभ्यः राज्य प्रशासनेभ्यः निःशुल्कं सूच्यौषधं प्रेषितं, यस्य लाभं 45 वर्षाधिकाः वयस्काः ग्रहीतुम् अर्हन्ति। मे मासस्य प्रथमदिवसतः 18 वर्षावधिकेभ्यः जनेभ्यः सूच्यौषधमिदम् उपलब्धं भविता। साम्प्रतं देशस्य निगमितक्षेत्रं समवायाश्च स्वीयकर्मकरेभ्यः सूच्यौषधसम्भरणाय उत्तरदायित्वं निभालयितुं पारयिष्यन्ति। अहम् एतदपि घोषयामि यत् भारत सर्वकार पक्षतः निःशुल्कं सूच्यौषधप्रदानस्य कार्यक्रमः अनागतेऽपि प्रचलिष्यति। राज्यानां कृते मम आह्वानमस्ति यत् तानि भारत सर्वकारस्य निःशुल्कं सूच्यौषधाभियानस्य लाभं स्वीयराज्यस्य अधिकाधिकेभ्यः जनेभ्यः प्रसारयन्तु। बान्धवः, वयं जानीमः यद् रोगावधौ अस्माकं कृते स्वीयपरिवारस्य अनुरक्षणं मानसिकदृशाति कठिनं भवति। परम् अस्माकं चिकित्सालयेषु परिचर्याकार्मिकैः एतद् दायित्वं सततं असंख्यरोगिणां कृते निभालनीयं भवति। एषः सेवाभावः अस्माकं समाजस्य सम्बलमस्ति। परिचर्याकार्मिकैः क्रियमाणायाः सेवायाः परिश्रमस्य च विषये कापि परिचारिका एव सम्यक्तया वर्णितुम् अर्हति। एतत् कृत्वा मया रायपुरस्य BR अम्बेडकर चिकित्सा महाविद्यालये सेवारता भगिनी भावना ध्रुव महाभागा मन की बात प्रसारणस्य कृते आमन्त्रिता अस्ति। सा नैकेषां कोरोना रोगिणाम् उपचारं क्रियमाणा अस्ति। आगच्छन्तु, तया संभाषामहे। मोदी जी, नमस्कारः भावना जी। भावना, आदरणीय प्रधानमंत्री महोदय, नमस्कारः। मोदी जी, भावना महोदये, आम महोदय। मोदी जी, मन की बात श्रोतॄन् कथयतु यत् भवत्याः परिवारे एतावदधिकानि दायित्वानि वर्तन्ते, तथापि भवती कोरोना रोगिणां सेवा कार्यरता अस्ति। कोरोना रोगिभिः साकं भवत्या यो अनुभवः जातः, देशवासिनः तम् अवश्यमेव श्रोतुम् उत्सुकाः। यतो हि या सिस्टर, परिचारिका वा भवति सा रोगिणः निकटतमा भवति, सुदीर्घकालं यावच्च भवति, येन असौ प्रत्येकं कार्यविधिं बोद्धुं शक्नोति। कृपया कथयतु। भावना, महोदय, कोविड विषयकः मम आहत्य अनुभवः मासद्वयस्य एव अस्ति। वयं 14 दिनानि यावत् कार्यं कुर्मः, तदनन्तरं कार्यविरामः दीयते। मासद्वयानन्तरं कोविड दायित्वं प्रत्यावर्तते। यदा सर्वप्रथमं मह्यं कोविड दायित्वं प्रदत्तं तदा मया स्वीयपरिवारजनेभ्यः सूचनैषा प्रदत्ता, तर्हि सर्वे आशङ्किताः जाताः। एषः मे मासः आसीत्।
तेर्यदा कथितं यत् पुत्री अवधानतया दायित्वं निभालनीयं तदाहं भावबद्धः अभवम्। पुनः यदा मम पुत्री पृष्टवती मातः अपि भवती कोविड दायित्वाय गच्छति तत्क्षणं मत्कृते अतीव भावपूर्णम् अवर्तत। परं यदा अहं गृहदायित्वं विहाय कोविड रोगिणां मध्ये अगच्छं तदा अवगतं यत् ते इतोप्यधिकतरं सम्भ्रमिताः आसन्। कोविड नाम्ना ते अतिशयं भीताः आसन्। श्रीमन्, ते नैवावगच्छन् यत् तैः साकं किं भवति, अनागते किं वा भविष्यति। तेषां भयम् अपाकर्तुम् अस्माभिः स्वस्थपरिवेशः उपस्थापितः। श्रीमन्, यदा वयं कोविड दायित्वं कर्तुं नियोजिताः तदा सर्वप्रथमं PPE आवरणं धारयितुं निर्दिष्टाः। PPE आवरणं धारयित्वा कार्यवहनम् अतीव कठिनं जायते। मया स्वीये मासद्वयस्य कोविड दायित्वे 14 दिवसानां चक्रेषु रोगीकक्षेषु सघन चिकित्सैकांशे पृथक्वासे च सर्वत्रैव कार्यनिर्वहणम् आचरितम्। मोदी जी, अर्थात् आहत्य तु भवती विगतैकवर्षतः एतद् दायित्वं निभालयति। भावना: आं महोदय, तत्र गमनात् पूर्वं मया स्वीय सहकर्मिणां विषये किमपि न ज्ञातमासीत्। परम् अस्माभिः दलसदस्यत्वेन स्वीयं कार्यं सम्पादितम्। रोगिणां याः अपि समस्याः अवर्तन्त ताः अस्माभिः समाहिताः। रोगिणां विषये ज्ञात्वा तेषां लाञ्छनम् अस्माभिः अपवारितम्। अनेके जनाः तु कोविड नाम्नैव भीताः आसन्। यदा वयं तेषां रोगेतिहासं जानीमः तदा रोगलक्षणानि उपस्थितानि अवर्तन्त, किन्तु ते भयकारणेन स्वीयपरीक्षणं नैव कारयन्ति स्म। वयं तेषां प्रबोधनं कृतवन्तः। यदा रोगः दुरवस्थां याति तावत् तेषां फुफ्फुसः संक्रमितः अजायत। तेभ्यः सघन चिकित्सा अनिवार्या जायते स्म। तदा ते सपरिवारम् आगच्छन्ति स्म। एवम् अस्माभिः नैक प्रसंगेषु दृष्टम्। श्रीमन्, अस्माभिः प्रत्येकं वयस्समूहेन साकं दायित्वं निर्व्यूढम्। येषु बालाः, महिलाः, पुरुषाः, वृद्धाश्च रोगिणः अवर्तन्त। तैः यदा अस्माभिः विलम्बकारणं पृष्टं तदा सर्वैः कथितं यद् वयं भयकारणेन पूर्वं नागताः। तदा ते अस्माभिः शिक्षिता यद् भयेन किमपि न भवति। भवन्तः अस्माकं सहयोगं कुर्वन्तु, वयं भवद्भिः साकं स्मः। भवन्तः यथा संविदम् आचरन्तु। एतदेव अस्माभिः कृतमस्ति श्रीमन्। मोदी जी, भावना महाभागे, भवत्या साकं सम्भाषणं मह्यम् अतीव रुचिकरम् अजायत। भवत्या स्वीयानुभवेन बहूनि उत्कृष्टविवरणानि प्रदत्तानि, येन देशवासिनः सकारात्मकं सन्देशम् अवश्यमेव अवाप्स्यन्ति। भवत्यै सुबहु धन्यवादाः। भावना: बहुशो धन्यवादाः महोदय, अनेकशो धन्यवादाः। जयतु भारतम् श्रीमन्। मोदी जी, जयतु भारतम्। भावना महाभागे, परिचारकवर्गस्य भवादृशा सहस्रशः लक्षशश्च भ्रातृभगिन्यः कुशलतया स्वीयकर्तव्यं निभालयन्ति। इयं हि अस्माकं सर्वेषां कृते महती प्रेरणा अस्ति। भवती स्वीयं स्वास्थ्यं प्रति अवहिता भवतु, स्वीयपरिवारस्यापि परिरक्षणं करोतु। सखायः, अस्माभिः साकं साम्प्रतं बेङ्गलूरुतः परिचारिका सुरेखा उपस्थिता अस्ति। सुरेखा केसी जनरल हॉस्पिटल इत्यत्र वरिष्ठ परिचारिकाधिकारिणी वर्तते। आगच्छन्तु, तस्याः अनुभवान् जानीमः। मोदी जी: नमस्ते सुरेखा महाभागे। सुरेखा: अहं देशस्य प्रधानमन्त्रिणा सम्भाषणावसरेण आत्मानम् अतीव गर्वितां सम्मानितां च अनुभवामि। मोदी जी: सुरेखा महोदये। आं श्रीमन्। मोदी जी: भवती सहकर्मी परिचारिकाभिः चिकित्सालयकर्मिभिश्च साकम् अतीवोत्कृष्टं कार्यं कुर्वन्ती अस्ति। भारतं हि भवतीं प्रति कृतज्ञं वर्तते। कोविड-19 विरुध्य प्रवर्तमाने संघर्षे नागरिकाणां कृते भवत्याः कः सन्देशः? सुरेखा: श्रीमन्, उत्तरदायी नागरिकत्वेन वयं स्वीयप्रतिवेशिनः प्रति विनम्राः भवेम। शीघ्रं परीक्षणेन यथोचितोपचारेण च वयं मृत्युमितिं न्यूनीकर्तुं पारयामः। यदि भवन्तः किमपि लक्षणम् अनुभवन्तु तावत् शीघ्रमेव एकान्तवासम् आचरन्तु। निकटस्थचिकित्सकानां परामर्शेन यथाशीघ्रं निदानं प्रवर्तयन्तु। एतद्रोगविषये समाजे जागृतिः प्रसारणीया अस्ति। सकारात्मकभावेन स्थातव्यं।
भीतिः उद्वेगश्च परिहर्तव्यौ। एतैस्तु रोगिणः स्थितिः दुस्तरा जायते। वयं स्वीय सर्वकारं प्रति धन्यवाद प्रदान पुरस्सरं सूच्यौषधं च प्रति गर्विताः स्मः। मया सूच्यौषधं सेवितं। स्वीयानुभवेनाहं भारतीय नागरिकेभ्यः घोषितुम् इच्छामि यत् किमपि सूच्यौषधं प्रतिशतं शतमितं प्रतिकारं सत्वरमेव नैवोत्पादयति। रोग प्रतिरोधक क्षमतायाः विकासे समयः अपेक्षितः भवति। सूच्यौषधं प्रति भयान्विताः न भवन्तु। कृपया सूच्यौषध सेवनं कुर्वन्तु। अस्य अतिन्यूनाः पार्श्वप्रभावाः सन्ति। अहम् एतमपि सन्देशं दातुमिच्छामि यत् गृहे तिष्ठन्तु, स्वस्था भवन्तु, रुग्णेभ्यः सम्पर्कं वारयन्तु, अनावश्यकं मुखनासिकां नेत्रे च मा स्पृशन्तु। कृपया सामाजिक दूरत्वम् आचरन्तु, सम्यक् मुखाच्छादनं धारयन्तु, नियमितं हस्तप्रक्षालनं कुर्वन्तु, गृहभेषजानां च सेवनम् आचरन्तु। आयुर्वैदिकं क्वाथं सेवन्तां, प्रतिदिनं बाष्पनस्यं मुखकवलं प्राणायामं चाचरन्तु। अन्तिमं च मुख्यं च यत् कृपया कोरोना योद्धॄन् विशेषज्ञान् प्रति संवेदनां धारयन्तु। वयं भवद्भ्यः समर्थनं सहयोगं चापेक्षामहे। वयं सम्भूय प्रतियोत्स्यामः। एतं संचारी रोगं च प्रतिकरिष्यामः। एषः जनानां प्रति मम सन्देशः। श्रीमन् मोदीजी, धन्यवादः सुरेखा महाभागे। सुरेखा, धन्यवादः श्रीमन्। सुरेखा महाभागे, भवती वस्तुतः अति कठिन समये संघर्षरता अस्ति। आत्मानं सम्भालयतु। भवत्याः परिवार कृतेपि मम पक्षतः भूयस्यः शुभकामनाः। अहं देशवासिनः समाह्वयामि यत् यथा भावनया सुरेखया च स्वीयानुभवेन वर्णितमस्ति, कोरोना संक्रमणस्य संघर्षाय सकारात्मक भावः अतीव आवश्यकः वर्तते। देशवासिभिश्चैषः सन्धारणीयः। सखायः चिकित्सकैः उपचारकार्मिकैश्च सहैव कालेऽस्मिन् प्रविधिज्ञाः रोगीवाहनचालकसदृशाः प्रथमपङ्क्तिस्थाः कर्मकराः अपि भगवन्तमिव कार्याणि कुर्वन्ति। यदा कश्चन एम्बुलेन्स् इति रोगीवाहनं कस्यचित् रुग्णस्य पार्श्वं प्रयाति तदा सः यानचालकः तस्मै देवदूतमिव प्रतिभाति। एतासां सर्वासां सेवानां विषये, एतेषाम् अनुभवविषये च अशेषदेशः नूनम् अवगच्छेत्। मया सार्धम् अधुना एतादृशः एव अन्यतमः सज्जनः अस्ति, श्रीमान् प्रेम वर्मा, यो हि रोगीवाहनस्य चालकः अस्ति। यथा हि अस्य नाम्ना प्रतीयते यत् श्री प्रेम वर्मा स्वीयं कार्यं नैजं कर्तव्यं च पूर्णप्रेम्णा निष्ठया च करोति। आगच्छन्तु, तेन सम्भाषामहे। मोदीजी, नमस्ते प्रेमजी। प्रेमजी, नमस्ते महोदय। मोदीजी, भ्रातः प्रेम। प्रेमजी, एवं महोदय। मोदीजी, भवान् निज कार्यविषये किञ्चित् विस्तरेण कथयतु। भवतः अनुभवमपि संविभाजयतु। प्रेमजी, अहं कैट्स् एम्बुलेन्स् इत्यत्र यानचालकस्य पदे कार्यं करोमि। तथा च यथेव नियन्त्रणकक्षः अस्मान् सारिण्याम् आकारणां करोति, अर्थात् द्व्यधिकशतसङ्ख्यातः आकारणा आगच्छति, वयं रोगिणः पार्श्वं प्रचलामः। विगतवर्षद्वयात् सततं वयं कार्यमिदं कुर्मः। स्वीयं किट इति उपस्करम् आधाय नैजं ग्लौस् इति हस्तकोशं मुखावरणं च परिधाय रोगिणं नीत्वा यत्र यस्मिन्नपि च चिकित्सालये सः सन्नेयः वयं शीघ्रातिशीघ्रं तं तत्र प्रापयामः। मोदीजी, भवान् तु वेक्सीन् इति सूच्यौषधस्य मात्राद्वयमपि स्वीकृतवान् ननु? प्रेमजी, एवं महोदय। मोदीजी, तर्हि अपरेपि औषधमिदं स्वीकुर्युः इति विषये भवतः को नाम सन्देशः? प्रेमजी, नूनं महोदय, सर्वेपि डोज इति मात्रामेनां स्वीकुर्युः। अपि चेदम् औषधं परिवारस्य कृतेपि हितावहं वर्तते। साम्प्रतं मम माता कथयति यदहं वृत्तिमेनां परित्यजेयम्। अहम् अकथयम्, माता, यदि अहमपि सेवामेनां त्यक्त्वा उपविशामि चेत् तदा को नाम कथं वा रोगिणः चिकित्सालयं प्रापयिष्यति? यतो हि सर्वेपि कोरोना कालेऽस्मिन् पलायन्ते, सर्वेपि भृतिं त्यक्त्वा प्रयान्ति। मातापि कथयति, सुत, वृत्तिमेनां परित्यजयति। अहम् अकथयम्, नैव मातः, अहं भृतिमेनां नैव त्यक्ष्यामि। मोदीजी, प्रेम महोदय, मातरं दुःखिनीं नैव करोतु, ताम् अवबोधयतु। प्रेमजी, एवं महोदय। मोदीजी, परं च भवता मातुः यत् वृत्तं प्रोक्तं तत्तु अतीव हृदयस्पर्शी वर्तते।
प्रेम जी एवं महोदय। मोदी जी, भवतः मात्रेपि मम प्रणामः निवेदनीयः। प्रेम जी एवं महोदय। मोदी जी, तथा च प्रेम महोदय, भवतः माध्यमेन ज्ञातं यत् अस्मदीयाः एते रोगीयानचालकाः अपि कियत् बृहत् संकटम् आदाय कार्याणि अनुतिष्ठन्ति। प्रेम जी एवं महोदय। मोदी जी, तथा च प्रत्येकमपि रोगीयानचालकस्य माता किं विचारयति? प्रेम जी, नूनं महोदय। मोदी जी, वृत्तमिदं यदा श्रोत्रीन् यावत् प्राप्स्यति। प्रेम जी एवं महोदय, नूनं विश्वसिमि यत् तेषां कृतेपि एतत् हृदयस्पर्शि वृत्तं भविष्यति। प्रेम जी एवं महोदय। मोदी जी, प्रेम जी, भूयो भूयः धन्यवादाः। भवान् एक प्रकारेण प्रेम्णः गंगां प्रवाहयति। प्रेम जी, धन्यवादाः महोदय। मोदी जी, धन्यवादाः भ्रातः। प्रेम जी, धन्यवादाः। सखायाः श्री प्रेम वर्मा तत्सदृशा च सहस्रशो जनाः अद्य स्वीयं जीवनं पणीकृत्य जनान् सेवन्ते। कोरोना संक्रमणं विरुध्य प्रवर्तमानेऽस्मिन् युद्धे यान्यपि जीवितानि संरक्षन्ते तेषु रोगिवाहनानां चालकानामपि सुमहत् योगदानमस्ति। प्रेम महोदय, भवते अशेष देशस्य भवतः सर्वेभ्यः सहकर्मिभ्यश्च कोटिशः साधुवादान्नहं सुतरां वितरामि। भवन्तः काले एव प्राप्नुवन्तः स्युः, जीवितानि संरक्षन्तः भवन्तुः। मम प्रियाः देशवासिनः, एतत्तु सत्यं यत् कोरोनातः अनेके जनाः संक्रमिताः जायन्ते, परं च कोरोनातः मुक्तानां पुनः स्वास्थ्यलाभावाप्तानां जनानां संख्यापि तावती एव अधिका अस्ति। गुरुग्रामस्य प्रीति चतुर्वेदी महोदया अपि नातिचिरमेव कोरोना संक्रमणं पराभूतवती। प्रीति महोदया मन की बात प्रसारणे अस्माभिः साकम् आत्मानं संयोजयति। तस्याः अनुभवाः अस्माकं सर्वेषां कृते सुबहु कार्यसाधकाः भविष्यन्ति। मोदी जी, प्रीति महोदये नमस्ते। प्रीतिः, नमस्ते महोदय, भवान् कथम् अस्ति? मोदी जी, सम्यक् अस्मि। सर्वप्रथमं तु अहं कोविड संक्रमणेन साकं साफल्यपुरस्सरं भवत्या विहितं संघर्षं प्रशंसामि। प्रीतिः, सुबहु धन्यवादः महोदय। मोदी जी, कामये यत् भवत्याः स्वास्थ्यम् इतः परमपि रङ्घसा भद्रतरं भवेत्। प्रीतिः, धन्यवादः महोदय। मोदी जी, प्रीति महाभागे? प्रीतिः, एवं महोदय। मोदी जी, अस्मिन् कोरोना प्रवाहे किं केवलं भवती एव प्रभाविता वा परिवारस्य अन्येपि सदस्याः पीडिताः सन्ति? प्रीतिः, नैव महोदय, अहम् एकाकिनी एव प्राभवम्। मोदी जी, अस्तु, भगवतः कृपा आसीत्। बाढम् अहमिच्छामि यत् भवती यदि स्वीय पीडायाः अस्य अवस्थायाः कांश्चन अनुभवान् संविभाजयिष्यति चेत् अस्य प्रसारणस्य श्रोतारः कदाचित् एतादृशे काले केन प्रकारेण आत्मनः सम्भालनं स्यादिति विषये मार्गदर्शनम् अवाप्स्यन्ति। प्रीतिः, एवं महोदय, अवश्यम्। महोदय, आरम्भिकायाम् अवस्थायाम् अहम् अतितराम् आलस्यम् अन्वभवम्। ततः परं च किञ्चित् कण्ठावरोधः अनुभूयते स्म। तदनु किञ्चित् अन्वभवं यत् एतानि कोरोना लक्षणानि सन्ति, अतः तद्विषयकं परीक्षणम् अकरवम्। अपरेद्युः विवरणावाप्तेः अनुपदमेव कोरोना संक्रमणम् अस्ति इति कृत्वा आत्मानम् एकान्तवासे अस्थापयम्। एकस्मिन् कक्षे विजनीभूय चिकित्सकैः साकं परामृष्टं, तदनुसारम् उपचारं च आरभम्। मोदी जी, भवत्याः द्रुतमेव कार्यानुष्ठानकारणात् निजपरिवारः संरक्षितः। प्रीतिः, एवं महोदय, अनन्तरम् अन्येषामपि परीक्षणं कारितं, ते च सर्वे कोरोनातः अप्रभाविताः आसन्। ततः पूर्वमहं स्वं विजनीकृत्य एकस्मिन् कक्षे अस्थापयम्। निजावश्यकतानुसारिणीं सर्वां सामग्रीम् आदाय एकस्मिन् कक्षे निरुद्धः अभवम्। युगपदेव चिकित्सकैः साकं पुनः परामृश्य तदनुसारम् औषधग्रहणं च आरभम्। महोदय, अहम् औषधग्रहणेन सहैव योगाभ्यासम् आयुर्वेदिकपथ्यं च प्रारभम्। युगपदेव क्वाथपानमपि आरब्धम्। प्रतिरोधकक्षमतां विवर्धयितुं महोदय, यदापि दिवसावसरे भोजनं कुर्वन्ती अस्मि, केवलं स्वास्थ्यवर्धकं प्रोटीन् इति प्रोभूजिनयुक्तमेव भोजनं कृतवती। सुबहुतरलं पदार्थम् अपिबम्, बाष्पादानं कृतं, गण्डूषं कृतवती, उष्णजलं च पीतवती। अहं प्रतिदिनम् एतानि सर्वाणि उपचारजातानि अनुष्ठितवती। अपि च महोदय, एकमति महत्त्वपूर्णं वृत्तं वक्तुं वाञ्छामि यत् एतेषु दिनेषु उद्विग्नता तु न कथमपि सेवनीया। मानसिकरूपेण अतितरां दृढतया भाव्यम्। एतदर्थं च योगाभ्यासेन बहु लाभम् अवाप्नवम्। प्राणायामाभ्यासं चापि कुर्वन्ती आसम्। एतदनुष्ठानेन सुखम् अनुभूयते स्म।
मोदी जी एवं शोभनं प्रीति महाभागे साम्प्रतं भवत्या प्रक्रिया पूर्णा भवती संकटात् बहिः निर्गता प्रीतिः एवं मोदी जी अधुना भवत्याः परीक्षणमपि नकारात्मकं वर्तते प्रीतिः एवं महोदय मोदी जी तर्हि साम्प्रतं स्वीय स्वास्थ्यस्य निभालनार्थं भवती किं करोति प्रीतिः महोदय योगाभ्यासं नैव अवरोधितवती मोदी जी अस्तु प्रीतिः अपि च साम्प्रतमपि क्वाथं पिबामि तथा च प्रतिरोधक क्षमतां विवर्धयितुं महोदय केवलं स्वास्थ्यवर्धकं भोजनं करोमि मोदी जी अस्तु प्रीतिः पूर्वं स्वस्मिन् उपेक्षां कुर्वन्ती आसम् तदाधृत्य विशेषावधानं ददामि मोदी जी धन्यवादः प्रीति महोदये प्रीतिः भूयो भूयः धन्यवादाः महोदय मोदी जी मह्यं प्रतीयते यत् भवत्या या सूचना प्रदत्ता सा अनेकेषां जनानां कृते लाभप्रदा सेत्स्यति भवती स्वस्था तिष्ठतु भवत्याः परिवारजनाः च स्वस्थाः सन्तु मदीया भूयस्य शुभकामनाः मम प्रियाः देशवासिनः यथाद्य अस्माकं चिकित्सा क्षेत्रीया जनाः अग्रिमपङ्क्तेः कर्मिणः अहर्निशं सेवाकार्येषु संलग्नाः सन्ति तथैव समाजस्य अन्येऽपि जनाः कालेऽस्मिन् पश्चवर्तिनो नैव वर्तन्ते देशः पुनरेकवारं सम्भूय कोरोना संक्रमणं विरुध्य युध्यति एतेषु दिनेषु पश्याम्यहं कश्चन एकान्तवासिभ्यः कुटुम्बेभ्यः औषधानि प्रापयति कश्चन शाकं दुग्धं फलादिकं च प्रापयति कश्चन निःशुल्कम् एम्बुलेन्स् इति रोगिवाहनस्य सेवाः रुग्णेभ्यः उपपादयति देशस्य पृथक् पृथक् कोणेषु अस्मिन् समाह्वानपूर्णेऽपि काले स्वयंसेवी संघटनानि अग्रे आगत्य अन्येषां साहाय्यार्थं यत्किमपि कर्तुं पारयन्ति तत् कर्तुं प्रयतन्ते अस्मिन् क्रमे ग्रामेष्वपि नूतना जागर्तिः परिदृश्यते कोविड नियमान् कठोरतया अनुपालयन्तः जनाः स्वीयग्रामान् कोरोनातः रक्षन्ति ये जनाः बहिस्तः आयान्ति तेषां कृते समुचिताः व्यवस्थाः अपि विनिर्मीयन्ते नगरेष्वपि अनेके युवानः अग्रे समुपागताः ये हि स्वीयेषु क्षेत्रेषु कोरोना प्रकरणानि नैव विवर्धेरनिति कृत्वा स्थानीयनिवासिभिः सम्भूय प्रयतन्ते अर्थात् एकतः देशः अहर्निशं चिकित्सालयानां श्वासित्राणां औषधानां च कृते कार्याणि आचरति अपरतश्च देशवासिनः अपि सर्वात्मना कोरोना समाह्वानं सम्मुखीकुर्वन्ति एषा भावना अस्मभ्यं कियतीं शक्तिं कियन्तं च विश्वासं ददाति एते येऽपि प्रयासाः विधीयन्ते समाजस्य सुबहु महत्सेवारूपाः सन्ति एते समाजस्य शक्तिं विवर्धयन्ति मम प्रियाः देशवासिनः अद्य वयं मन की बात प्रसारणे पूर्णां चर्चां कोरोना महामारीम् आधृत्येव कृतवन्तः यतो हि अद्य अस्मदीया सर्वोत्कृष्टा प्राथमिकता अस्ति अस्य व्याधेः पराभवः अद्य भगवतः महावीरस्य जयन्त्यपि वर्तते अवसरेऽस्मिन् सर्वेभ्यः देशवासिभ्यः शुभकामनाः वदामि भगवतः महावीरस्य सन्देशः अस्मान् तपसः आत्मसंयमस्य च प्रेरणां ददाति साम्प्रतं रमजानस्य पवित्रमासः अपि प्रवर्तते अग्रे बुद्धपूर्णिमा अपि अस्ति गुरोः तेग बहादुरस्य 400तमं प्रकाश पर्व अप्यस्ति अन्यतमं महत्वपूर्णं दिनं पोचिशे बोईशाख इति टैगोर जयन्त्याः वर्तते एतानि सर्वाण्यपि अस्मान् स्वीयानि दायित्वानि निभालयितुं प्रेरयन्ति नागरिकरूपेण वयं स्वीये जीवने यावता कौशलेन स्वीयानि कर्तव्यानि निभालयिष्यामः संकटमुक्ताः भूत्वा भविष्यमार्गोपरि तावत्या तीव्रगत्या अग्रेसरिष्यामः अनया कामनया साकं भवतः सर्वान् पुनरेकवारं साग्रहं कथयामि यत् वैक्सीन इति सूच्यौषधम् अस्माभिः स्वीकर्तव्यं तथा च पूर्णमपि अवधानं सन्धारणीयम् औषधमपि अनुशासनमपि मन्त्रोऽयं न कदापि विस्मरणीयः वयं शीघ्रमेव सम्भूय अस्याः आपदः बहिः आगमिष्यामः अमुना विश्वासेन साकं भवद्भ्यः सर्वेभ्यः भूयांसः धन्यवादाः नमस्कारः।